श्रीमद्भागवत् दशमस्कन्ध अथ दशमोऽध्यायः राजोवाच कथ्यतां भगवन्नेतत्तयोः शापस्य कारणं यत्तद्विगर्हितं कर्म येन वादे वर्षेस्तमः श्रीशुक उवाच रुद्रस्यानुचरौ भूत्वा सुदृप्तौ धनदात्मजौ कैलासो ये मन्दाकिन्यां मदोत्कटौ वारुणीमदिरां पीत्वा मदा मदाघूर्णितलोचनौ स्त्रीजनैरनुगायद्भिश्चेरतुः पुष्पिते वने अन्तः प्रविश्य गङ्गायामम्भोजवनराजिनि चिक्रीडतुर्युवतिभिर्गजाविवकरेणुभिः यदृच्छया च देवर्षिर्भगवांस्तत्र कौरव अपश्यन्नारदो देवौ क्षीबाणौ समबुध्यत तं दृष्ट्वा व्रीडिता देव्यो विवस्त्रापशङ्किताः वासांसि पर्यधुशीघ्रं विवस्त्रौ नैव गुह्यकौ तौ दृष्ट्वा मदिरामत्तौ श्रीमदान्धौ सुरात्मजौ तयोरनुग्रहार्थाय शापं दास्यन्निदञ्जगौ नारद उवाच नह्यन्यो जुषतो जोष्यान्बुद्धिभ्रंशो रजोगुणः श्रीमदादाभिजात्यादिर्यत्र स्त्रीद्युतमासवः हन्यन्ते पशवो यत्र निर्दयैरजितात्मभिः मन्यमानैरिमं देहमजरामृत्युनश्वरं देवसंज्ञितमप्यन्ते कृमिविड्भस्मसंज्ञितं भूतधृक् तत्कृते स्वार्थं किं वेद निरयो यतः देहः किमन्नदातुः स्वं निषेक्तुर्मातुरेव च मातुः पितुर्वा बलिनः क्रेतुरग्नेः शुनोऽपि वा एवंसाधारणन्देहमव्यक्तप्रभवाप्ययं कोविद्वानात्मसात्कृत्वा हन्ति जन्तुर्नृपे सतः असतः श्रीमदान्धस्य दारिद्र्यं परमञ्जनम् आत्मौपम्येन भूतानि दरिद्रः परमीक्षते यथा कण्टकविद्धाङ्गो जन्तुर्नेच्छति तां व्यथां जीवसाम्यं गतो तथा विद्धकण्टकः दरिद्रो निरहंस्तभो मुक्तः सर्वमदैरिह कृच्छ्रं यदृच्छयाप्नोति तद्धि तस्य परन्तपः नित्यं क्षुत्क्षामदेहस्य दरिद्रस्यान्नकाङ्क्षिणः इन्द्रियाण्यनुशुष्यन्ति हिंसापि विनिवर्तते दरिद्रस्यैव युज्यन्ते साधवः समदर्शिनः सद्भिक्षिणोति तन्तर्षं तत आराद्विशुध्यति साधूनां समचित्तानां मुकुन्दचरणैषिणाम् उपेक्ष्यैः किं धनस्तम्भैरसद्भैरसदाश्रयैः तदहं मत्तयोर्माध्व्या वारुण्या श्रीमदान्धयोः तमोमदं हरिष्यामि स्त्रैणयोरजितात्मनोः यदिमौ लोकपालस्य पुत्रौ भूत्वा तमःप्लुतौ न विवाससमात्मानं विजानीतः सुदुर्मदौ अतोर्हतस्थावरतां स्यातां नैवं यथा पुनः स्मृतिः स्यान्मत्प्रसादेन तत्रापि मदनुग्रहात् वासुदेवस्य लब्ध्वा दिव्यश रच्छते भूयो लब्धती भविष्य श्रीशुक उवाच एव्वा स देवर्षिगारायणाश्रम नलकूबरमणिग्रीवा सूरयमलार्जुनौषेर्भागवत मुख्य सत्यम कर्त वचो हरी जगाम शनकस्ताम यमलार्जुनौ देवर्षिर्मे प्रियतमो यदि धनदात्मज तथा साधय्यामी यद्गीतं तन्महात्मना इत्यन्तरेणार्जुनयोः कृष्णस्तु यमयोर्ययौ आत्मनिर्वेशमात्रेण तिर्यग्गतमुलूखलं बालेन निष्कर्षयतान्वगुलूखलं तद् दामोदरेण तरसोत्कलिताङ्घ्रिबद्धौ निष्पेततुः परमविक्रमितातिवेपस्कन्धप्रवालविटपौ कृतचण्डशब्दौ तत्र श्रेया परमयाक कुबस्सुरंतौ सिद्धा उपेत्य कुजयो रिवजात वेदः कृष्णं प्रणम्य शिरसाखिल लोकनाथं बद्धंजलि विरजसाविदमू चतुस्म कृष्ण कृष्ण महायोगेन्त्स्वाद्य पुरुषः परः व्यक्ताव्यक्तमिदं विश्वं रूपन्ते ब्राह्मणा विदुः त्वमेक देहा स्वात्मे इंद्रियेश्वर त्वमेव कालो भगवान विष्णुरव्यय ईश्वर त्व महान प्रकृति सूक्ष्म रजसत्वतमोमयी त्वमेव पुरुषोध्यक्ष सर्वक्षेत्र विकार वित् गृह्यमाणस्तमग्राह्यो विकार प्राकृतर्गुण कौन्विहारहति विज्ञा प्राक्सिद्धम गुणसंवृतः तस्मेहि तो ब्यं भगवते वासुदेवा यवेदसे आत्मद्योतकुणाश्चन्नामहिमने ब्रह्मणे नमः यस्यावताराग्न्यायन्ते शरीरेश्वरीरिनः तस्तेिरतुल्यातीश्येरिवीर्येरिदेहिश्वसंगतैः हि सभवान सर्वलोकस्य भवाय विभवायच अवतीरणों शभागे न साम्प्रतम पतिराशिशाम नमः परमकल्याण नमः परममङ्गल वासुदेवाय शान्ताय यदूनां पतये नमः अनुजानीहि नौ भूमंस्तवानुचरकिङ्करौ दर्शनं नौ भगवत ऋषेरासीदनुग्रहात् वाणीगुणानुकथने श्रवणौ कथायां हस्तौ च कर्मसुमनस्तव पादयोर्नः स्मृत्यांशिरस्तव निवासजगत्प्रणामे दृष्टि सतान् दर्शनेस्तु भवत्तनुनां श्री शुक उवाच इथं संकीर्तितस्तस्ताब्याम भगवान गोकुलेश्वरः दामनाचो लुखलेबद्धः प्रहसन्नाः गुह्यकौ श्री भगवान उवाच ज्ञातं मम पुरैवेत दृशिणा करुणात्मना यत् श्रीमदानधयुर्वाग्भिरविभ्रंशो अनुग्रह कृतः साधूनां समचित्तानां सुतरां मत्कृतात्मनां दर्शनान्नो भवेद्बन्धः पुंसोक्ष्णोः सवितुर्यथा तद्गच्छतं मत्परमौ नलकूबरसादनं सञ्जातो मयि भावो वामीप्सितः परमो उवाच इत्युक्तौ तौ परिक्रम्य प्रणम्य च पुनः पुनः बद्धोलुखलमामन्त्र्य दिशमुत्तराम। इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे नारदशापु नाम दशमोऽध्यायः श्रीकृष्णार्पणमस्तु